गणेशपुराणं क्रीडाखण्ड षट्चत्वारिंशोऽध्यायः। ढुण्डिराज्ञे ज्योतिषीरूपं धास्यति। मुनिरुवाच अविमुक्तवियोगेन परितप्त शिवस्तदा सर्वार्थवशगं ढुण्ढिं नत्वा प्रार्थयेदातुरः। शिव उवाच पञ्चानामपि भूतानां कारणानां च कारणं चिदानन्दघनो विश्वध्येयो वेदान्तगोचरः। प्रधानं पुरुषश्चासि गुणत्रये विभागकृत् विश्वव्यापी विश्वनिधिर्विश्वरक्षणतत्परः। नानावतारकृच्चासि भूभारहरणोद्यतः देवानां पालने शक्तो दैत्यानां निधने तथा द्विजानां चैव धर्माणाम् आर्तानां शरणैषिणां स्वेच्छया पत्यतां याते त्वयि ब्रह्मस्वरूपिणी। कमन्यं शरणं यामि काशीवीरः दुःखितः। ढुण्ढिरुवाच अन्यानेव प्रेषयसि सर्ववेद्यविशारदान् सर्वदर्शी कियर्थं त्वं मोहमेषि सदाशिव। शिव उवाच इदानीमेव गच्छ त्वम् अविमुक्तं गजानन। देवोदासस्य विघ्नार्थं मम कार्यार्थसिद्धये मायया मोहय जनं पुण्यं येनास्य हीयते। ढुण्डिरुवाच यामि शीघ्रं महादेव न चिन्तां कर्तुमर्हसि साधयिष्ये तव हितं दर्शयिष्ये निजां पुरीं। बहिष्कृत्य दिवोदासं जनपापविभागिनम्। मुनिरुवाच इत्युक्त्वा शिवमानम्य पार्वतीं च षडाननम् प्रदक्षिणीकृत्य तथा नारदे गुरुमेव च प्रस्थितोऽखिलविद्यानां कलानां च निधिर्विभुः। प्राप्य वाराणसीं पुण्यां पुण्यमवास्य दृष्टवान् ज्योतिर्विदभवत्सद्यस्तस्य पापमलक्ष्यसः। रुक्मकान्तेर्दिव्यदेहो मुक्तामाला विभूषितः कटिसूत्रं च नाभौतो महारत्नविभूषितम्। पीतवस्त्रपरिधानो दिव्यगन्धानुलेपनः कामातिसुन्दरतनुः कामिनी जनमोहनः। पतिव्रताश्च या नार्यश्चक्रमुस्ता अपि द्विजं मनसा चिन्तितं प्रश्नं वदते स्माक्कीलं तु सः। अथ पतिव्रता नार्यः प्रश्नं प्रष्टुं तमन्वयुः विहाय बालकान् भर्तॄन् भ्रातॄनन्यान् सुहृज्जनान् स्वप्
स्वप्नान् वदति लोकानां स्वमाया दर्शेतानसो सेवतां सर्वलोकानां ददाति सुबहून् वरान् तद्वरस्य प्रभावेण दुष्टकुष्ठो विनश्यति पुत्रिण्य सर्ववन्ध्याश्च जातास्तद्वरदानतः हस्तं दृष्ट्वा महाभाग्यं कर्माणि कथयत्यसौ यद्यद्येन च सम्भुक्त भोक्ष्यमाणं च तत्क्षणात् विस्मितो नगरे लोकः सर्व आसीन्मुदान्वितः नेदृशो ब्राह्मणो दर्शे सर्ववेत्ता गुणाकरः न भूतो न भविष्यो वा इति लोका वदन्त्यमुम् पूजयन्ति धनैरत्नैर्ज्ञात्वा प्रत्ययमस्यते हस्ते धृतानि वस्तूनि कथयत्येव तत्क्षणात् दरिद्रस्य प्रयत्नस्य प्रष्टुं यातस्य वेत्यसो अभिप्रायं स्वयं तस्य ब्रूते त्रिदिनमन्तरा भविष्यसि धनाढ्यस्त्वं तथैवासो भवत्यपि गतं नष्टं कथयति यथा यत्तथा भवेत् एवमाचक्षतस्तस्य ढुण्ढेर्विप्रस्वरूपिणः द्वित्रिमासैर्गता वार्ता राजकर्णे जनेरिता जनावुचुः राजपत्न्योऽपि याश्चान्याः पातिव्रत्यपरायणाः एतावत् कालपर्यन्तं नो भजन्नन्यदेवताः विना पतिं गतास्तास्तु विनाज्ञां तं निरीक्षितुम् न भविष्यते पुत्रो वा कन्या वेत्ति विचारितुम् सखीभिस्तु निषिद्धास्ता ढुण्डिरत्र गमिष्यति आकार्यं तु ततस्तास्तु रहस्ये तमोपानयन् उपवेश्यासने रम्ये राजपत्न्य प्रपूजिरे प्रक्षाल्य चरणद्वन्द्वं तद्दर्शन सुविह्वलाः कस्तूरिचन्दनं तस्य शरीरे पर्यमर्दयन् निकटे तस्य काचित्तु भूत्वा दाद्वीटिका स्वयं पप्रचुर्बहो प्रश्नास्तं सर्वां एवाब्रवीच सः प्रत्ययेतु समुत्पन्ने सर्वास्तास्तु विसिस्मिरे एवं ता प्रत्यहं तस्य दर्शनं पूजनं स्वयं त्यक्त्वा ता गृहकार्याणि चक्रोत्सर्वास्तु तत्पराः नैतादृशो दृष्टपूर्वो भूतभव्यभविष्यवेत् इत्यब्रुवन् स्तुवन्त्यस्तं सर्वज्योतिर्विदुत्तमम् उत्थिते राज्ञिता शीघ्रं विससर्जोक्षणादमुम् पतिभावं परित्यज्य तमेवाचिन्तयन् सदा दिवो दासोऽपि तं ज्ञात्वा समाकार्येण नाम च श्वासने तं परिस्थाप्य पुपूजे विष्टरादिभिः
गामर्घ्यं च धनं वस्त्रम् अर्पयामास सादरम् यद्यत्तं परिपप्रच्छ तत्सर्वं स मुधा ब्रवीत् विस्मृत्य निजदेवं स तमेवाचिन्तयन् नृपः रहस्ये परिपप्रच्छ प्रश्नान् नानाविधान् बहून् प्रत्ययेतो समुत्पन्ने प्रार्थयामास सादरम् ग्रामान् धान्यं धनं दास्ये तिष्ठात्र निकटे मम चमत्कारा बहुविधा दृष्टा यस्मान्मया त्वयि तत जगाद ढुण्डिस्तं प्रपञ्चरहितो नृपम् स्त्रीपुत्रकन्यागाराजी त्यक्त्वा वाराणसीमगाम् न ग्रामान् धनं धान्यं रोचते मे स्पृहस्यते एकं वदामि ते वाक्यं हृदि तत्कर्तुमर्हसि इतः सप्तदशे राजन् दिने कोऽपि भरपुमान् आगत्य स वदेत्यत्तत् कर्तव्यम् अविचारतः हितं ते परमं राजन् भविष्यति न संशयः एतावता मया लब्धा ग्रामाधान्यं धनानि च एतावता मया लब्धा ग्रामाधान्यं धनानि च इति श्रीगणेशपुराणे क्रीडाखण्डे बालचरिते 44 अध्यायः।